चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। एवम् इदानीं वयम् आरम्भं कुर्मः। ह्यः अस्माकं विषयः आसीत् वयम् इदानीं 95तमकारिकातः अस्माकं कश्चन विषयः आरब्धः। तत्र ध्वनिकालः स्फोटे इति विषयः अस्माभिः आरब्धः। तत्र वयं 95 95 इति श्लोकद्वयं कारिकाद्वयं वयं तत्र दृष्टवन्तः। तत्र कारिकाद्वयं प्रथमकारिकायां तत्र अभिव्यञ्जक नित्यशब्दः ध्वनिना अभिव्यक्तः भवति। अभिव्यक्ताः सर्वे अनित्याः भवन्ति इति तत्र कश्चन विषयः चर्चितः। तस्य उत्तरं तत्र न च अनित्येष्वभिव्यक्तिर्नियमेन व्यवस्थिता आश्रयैरपि नित्यानां जातीनां व्यक्तिरिष्यते इति। व्यक्तिः एवमेवं भवति, परन्तु तत्र गोत्वं घटत्वम् इत्यादि जातित्वं तत्र अभिव्यक्तं भवति इति तत्र तदुक्त्वा तस्य खण्डनं कृतम्। अभिव्यक्ति इति नित्यानाम् अनित्यानामेव अभिव्यक्तिः भवति अथवा नित्यानाम् अभिव्यक्तिः न भवति इति विषये काचन चर्चा जाता। तस्य उत्तरमपि तत्र उक्तं। देशादिभिश्च सम्बन्धो दृष्टकायवतामिह देशभेदविकल्पेऽपि न भेदो ध्वनिस्फोटयोः इति तत्र तस्मिन् विषयेपि उत्तरम् उक्तम्। एतद्वयम् उक्त्वा अग्रे पुनः विषयः एवमस्ति। अत्र अवतारिका एव किञ्चित् दीर्घा भवति। अवतारिकां प्रतिपादयामि। अवतारिकोत्तरं तत्र वयं विषयं प्रति आगच्छामः, श्लोकं प्रति आगच्छामः। विषयः एवमस्ति। ध्वनेः शब्दस्य च परस्परभावः व्यङ्ग्यव्यञ्जकभावः इति अस्माभिः उक्तं पूर्वं। सः युक्तः नास्ति इति तत्र पूर्वपक्षः। सः योग्यः नास्ति, अर्थात् तथा अङ्गीकर्तुं न शक्यते इति। ध्वनेः तथा शब्दस्य ध्वनि शब्दयोः व्यञ्जकभावः। ध्वनिः व्यञ्जकः, शब्दः व्यङ्ग्यः। एतद् योग्यं नास्ति। किमर्थम् इत्युक्ते व्यङ्ग्यव्यञ्जकयोः कश्चन नियतः भावः नास्ति इति तस्य हेतुः उच्यते। व्यङ्ग्यव्यञ्जकयोः कश्चन नियतः भावः नास्ति। कथम् इत्युक्ते यदा दीपः व्यञ्जकः अस्ति, दीपः व्यञ्जकः अस्ति। दीपः पटं व्यञ्जयति। व्यञ्जकः अस्ति दीपः। दीपः व्यञ्जकः अस्ति, दीपः पटं व्यञ्जयति। परन्तु दीपः पटमेव व्यञ्जयति इति नास्ति। दीपः घटमपि प्रकाशयति। तर्हि व्यञ्जकः प्रकाशः एकमेव प्रकाशयति व्यञ्जयति इति नास्ति। सः व्यञ्जकः
अपरमपि प्रकाशयति इत्युक्ते तत्र नियतभावः नास्ति। प्रकाशः घटमेव प्रकाशयति इत्यपि नास्ति, प्रकाशः पटमेव प्रकाशयति इत्यपि नास्ति। तर्हि तत्र कथं व्यङ्ग्यव्यञ्जकभावं वयं वक्तुं शक्नुमः? तत्र नियतत्वं नास्ति। द्वितीयः विषयः, दीपः, दीपेन घटः प्रकाशितः भवति इति भवता उक्तम्, परन्तु घटस्य प्रकाशकत्वं दीपेनैव भवेत् इत्यपि नास्ति, तथापि नास्ति। दीपस्य प्रकाशकत्वं घटेनैव भवेत् इति तु नास्ति। किमर्थं नास्ति? यदा घटस्य व्यञ्जकत्वं, घटस्य दर्शनं, घटस्य प्रकाशनं सूर्यप्रकाशेनापि भवितुमर्हति, दीपस्य प्रकाशेनैव भवति इति नास्ति। सौदामिन्या भवितुमर्हति, यदा लैट्निंग भवति, जटिललता सौदामिनी, तयापि भवितुमर्हति। तर्हि घटस्य प्रकाशनाय, तस्य घटः इति तस्य प्रकाशनाय व्यञ्जकरूपेण दीपः एव अपेक्षितः इति नास्ति। दीपस्य स्थाने अन्येन केनापि, यदा सूर्यप्रकाशेन वा सौदामिन्या वा अन्य केनापि प्रकारेणापि घटस्य प्रकाशकत्वं, प्रकाशः तु भवत्येव। तर्हि यदि एवं भवति चेत् व्यङ्ग्यव्यञ्जकयोः तर्हि कथं वयं नियतभावत्वं वक्तुं शक्नुमः? अत्र व्यञ्जकः दीपः, परन्तु तेनैव प्रकाशयेत् इत्यपि नास्ति। अनन्तरम् अपरः तु दीपेन घटः एव प्रकाशयति इत्यपि नास्ति। तर्हि कुत्रापि किं नास्ति? व्यङ्ग्यव्यञ्जकयोः नियतः कश्चन भावः नास्ति इति दृष्टान्तं दर्शयति। इति दृष्टान्तः। तं दृष्टान्तं दर्शयित्वा आचार्यः तत्र पूर्वपक्षम् उपस्थापयति। एवमेव व्यङ्ग्यस्य शब्दस्य ध्वनेः च व्यङ्ग्यव्यञ्जकभावः अस्ति इत्युक्ते तत्र कण्ठस्थाने ध्वनेः आघातेन अकारः निस्सरति, तालुस्थाने ध्वनेः अभिघातेन इकारः भवति इति अस्ति। तर्हि तत्र किमस्ति? कण्ठस्थाने ध्वनेः आघातेन शब्दस्य ध्वनेः व्यङ्ग्यव्यञ्जकभावः अस्ति इत्युच्यते चेत् ध्वनेः अभिघातेन, ध्वनेः आघातेन अकारः, तालुस्थाने अभिघातेन ध्वनेः इकारः तथा भवति। परन्तु इदानीं पूर्वनियमानुसारं, पूर्वं यदा वयं दृष्टवन्तः तत्र स एव वर्णः भवेत् इत्यपि नास्ति। कारणं व्यङ्ग्यव्यञ्जकयोः तत्र किं नास्ति? नियतस्वभावः नास्ति। तस्मात् एतेषाम् अभिप्रायः कः इत्युक्ते व्यङ्ग्यव्यञ्जकयोः ध्वनेः अनन्तरं शब्दस्य च व्यङ्ग्यव्यञ्जकसम्बन्धापेक्षया जन्यजनकभावः योग्यः इति तेषाम् अभिप्रायः। ध्वनिना ध्वनि जनकं भवति, ध्वनिना शब्दः जन्यः भवति इति जन्यजनकभावः इति तत्र आशयः। जन्यजनकभावः योग्यः भवति इति कश्चन अभिप्रायः। कथम् इत्युक्ते यदा तन्तुना पटः भवति, तन्तुसंयोगः, तन्तुना पटः भवति, कपालः यदा घटस्य अर्थभागः,
घटस्य अर्धभागेन द्वौ अर्धभागौ मिलित्वा कपालद्वयसंयोगेन घटः जायते। तर्हि तन्तुना पटः कपालद्वयसंयोगेन घटः एव भवति, विपरीतं तु न भवति। तन्तुना तु घटः वा कपालद्वयसंयोगेन पटः वा निर्मातुं न शक्यते। तर्हि तत्र कश्चन जन्यजनकभावः अस्ति। तद्वत् कण्ठेन अकारः भवति, तालुना इकारः भवति। एतस्य परिवर्तनं कर्तुं न शक्यते। कण्ठेन अकारः उच्चार्यते, तालुना इकारः उच्चार्यते। तयोः परस्पर परिवर्तनं तु न शक्यते। तस्मात् यदा पूर्वमुक्तं तद्वत् अत्रापि ध्वनेः शब्दस्य च जन्यजनकभावः योग्यः इति कश्चन अभिप्रायः। व्यङ्ग्यव्यञ्जकभावापेक्षया अत्र जन्यजनकभावः योग्यः इति कश्चन अभिप्रायः मनसि निधाय आचार्यः तस्य खण्डनं कर्तुं प्रयत्नं करोति। तस्य खण्डनम् अनया कारिकया क्रियते। किञ्चित् दीर्घम् उपस्थापनं कृतवान्। किमर्थम् इत्युक्ते पुनः कारिकायाः विवरणं तावत् आवश्यकं नास्ति। तर्हि एतावत् दीर्घविवरणेन विषयः अवगतः स्यात्। अन्ततो गत्वा सारांशः एषः ध्वनिशब्दयोः अथवा शब्दध्वनिद्वयोः व्यङ्ग्यव्यञ्जकभावः योग्यः नास्ति, जन्यजनकभावः योग्यः इति पक्षं खण्डयितुम् आचार्यः अग्रिमश्लोकेन करोति। अग्रिमश्लोकेन तस्य खण्डनं कर्तुं प्रयत्नः पठामः। वयं पठित्वा अग्रे गच्छामः। ग्रहणग्राह्ययो सिद्धा नियता योग्यता यथा व्यङ्ग्यव्यञ्जकभावेन तथैव स्फोटनादयोः पुनरेकवारं। ग्रहणग्राह्ययो सिद्धा नियता योग्यता यथा व्यङ्ग्यव्यञ्जकभावेन तथैव स्फोटनादयोः पश्यतु, मम गृहस्य पार्श्वे बहु ध्वनिः, वाहनानि बहु गच्छन्ति। ग्रहणग्राह्ययोः सिद्धा नियता योग्यता यथा व्यङ्ग्यव्यञ्जकभावेन तथैव स्फोटनादयोः इति पदच्छेदः। ग्रहणग्राह्ययोः सिद्धा नियता योग्यता यथा व्यङ्ग्यव्यञ्जकभावेन तथैव स्फोटनादयोः इति तत्र पदच्छेदः। अन्वयार्थं पश्यामः। ग्रहणग्राह्ययोः, ग्रहणग्राह्यः ग्रहणस्य
तदा ग्राह्यस्य च। ग्रहणं नाम इन्द्रियाणि, ग्राह्यं नाम ग्रहणं नाम विषयः, ग्राह्यं नाम विषयः इन्द्रियाणि। तर्हि ग्रहण ग्राह्ययोः, ग्राह्यं नाम यस्य ग्रहणं भवति तद् ग्राह्यम् इत्युक्ते विषयाः रूप रस गन्ध स्पर्शादि सर्वं तत्र। ग्रहणं केन भवति? इन्द्रियैः भवति। तर्हि ग्रहण ग्राह्ययोः इत्युक्ते इन्द्रियाणां तथा विषयाणां च योग्यता नियता वर्तते। तत्र एकैकस्य इन्द्रियस्य एकैकस्य विषयग्रहणे योग्यता नियता अस्ति, निश्चिता वर्तते। उदाहरणाय चक्षुरिन्द्रियेण रूपस्य ग्रहणं भवति, घ्राणेन्द्रियेण गन्धस्य योग्यता अस्ति। तर्हि एकैकस्य अवयवस्य इन्द्रियस्य एकैकेन विषयेण सह तस्य योग्यता निश्चिता वर्तते। गन्धग्राहकत्वं घ्राणस्य योग्यता, चक्षुः रूपग्राहकं भवति। यथा गृह्यते अनेन इति ग्रहणं, ग्रहणं नाम चक्षुरादि इन्द्रियाणि गृह्यते अनेन इति ग्रहणं, चक्षुरादि इत्यर्थः। ग्राह्यं नाम रूपादि, एतयोः द्वयोः इत्युक्ते ग्रहण ग्राह्ययोः इति योग्यता। योग्यता यदा उदाहरणाय चक्षुषि रूपग्राहकता, घ्राणे गन्धग्राहकता इति तत्र चक्षुविषये। विपरीतरूपेण यदि वयं रूपं पश्यामः, तत्र रूपे चक्षुर्ग्राह्यता, रूपस्य ग्रहणं केन इन्द्रियेण भवति? चक्षुना भवति। तर्हि रूपे चक्षुर्ग्राह्यता, गन्धे घ्राणग्राह्यता नियता भवति। इत्युक्ते चक्षुरेव रूपग्राहकं भवति, घ्राणमेव गन्धग्राहकं भवति इति नियतत्वेन सिद्धा अस्ति, निश्चितरूपेण वर्तते तत् इति तस्य आशयः प्रथमपङ्क्तेः। अर्थात् ग्रहण, यत् दृष्टान्तमस्ति, ग्रहणग्राह्ययोः योग्यता नियता वर्तते, तत्तु निश्चितं भवति। यथा इति योचनीयम् अस्माभिः। यथा ग्रहणग्राह्ययोः, यथा इति शब्दस्य वयं तत्र अध्याहारं कुर्मः आरम्भे। यथा ग्रहणग्राह्ययोः योग्यता नियता वर्तते, तथैव तेनैव प्रकारेण किं भवति? तेनैव प्रकारेण स्फोटनादयोः, स्फोटस्य तथा नादस्य, नादस्य नाम ध्वनि इत्युक्ते शब्दस्य ध्वनेः च व्यङ्ग्यव्यञ्जकभावेन योग्यता सिद्धा वर्तते। तत्पूर्वमेव सिद्धमस्ति। अर्थात् तथैव यथा ग्रहणग्राह्ययोः एकस्य अवयवस्य एकस्य विषयस्य ग्रहणे योग्यता नियता वर्तते, एकस्य विषयस्य एतेन ग्रहणेन इन्द्रियेण ग्रहणं भवति इति निश्चितमस्ति। यथा ग्रहणग्राह्ययोः योग्यता नियता वर्तते, तथैव स्फोटनादयोः, स्फोटस्य तथा ध्वनेः च व्यङ्ग्यव्यञ्जकभावेन योग्यता, स्फोटनादयोः व्यङ्ग्यव्यञ्जकभावेन
कंठाद्यभिघातज ध्वनिः एव व्यञ्जकः न अन्यः। ध्वनिरेव व्यञ्जकः भवति न अन्यः इति तत्रापि योग्यता सिद्धा वर्तते। सिद्धा वर्तते इत्युक्ते अनुभवसिद्धमस्ति इत्यर्थः। कारण घ्राणेन्द्रियस्य तदनन्तरं तत्र गन्धस्य घ्राणेन्द्रियस्य तथा नेत्रेन्द्रियस्य तत्सर्वं वस्तुतः तत्र सदृशेन्द्रियग्राह्याः भवन्ति। तत्र तत्र पश्यतु, रूपग्रहणाय चक्षुः, गन्धग्रहणाय नासिका, एतत्तु निश्चितमस्ति। तद्वदत्रापि किं स्फोटनादयोः व्यङ्ग्यव्यञ्जकविषभावः अपि व्यङ्ग्यव्यञ्जकभावेन योग्यता अपि किं भवति, सिद्धा वर्तते। तत्पूर्वमेव सिद्धमस्ति। तदत्र किमपि नावीन्यं नास्ति। तत्र नावीन्यं नास्ति, तत्पूर्वमेव सिद्धमस्ति इति तस्य कारिकायाः आशयः। तावदेव तस्मिन् विषये वक्तव्यमस्ति। तर्हि पूर्वोक्त जन्यजनकभावः अस्ति, अत्र व्यङ्ग्यव्यञ्जकभावः नास्ति इति पूर्वपक्षस्य आचार्यः अत्र अनया कारिकया खण्डनं करोति। यथा ग्रहणग्राह्ययोः योग्यता नियता वर्तते, तथैव स्फोटनादयोः व्यङ्ग्यव्यञ्जकभावेन योग्यता सिद्धा वर्तते इति तत्र कारिकायाः अन्वयः। अर्थः तु स्पष्टः जातः इति मन्ये। तर्हि वयम् अग्रे गच्छामः। कारिकामेतां पठित्वा अग्रे गच्छामः। ग्रहणग्राह्ययो सिद्धा ग्रहणग्राह्ययो सिद्धा नियता योग्यता यथा व्यङ्ग्यव्यञ्जकभावेन तथैव स्फोटनादयोः अग्रिमा कारिका। इदानीं पूर्वोक्त विषये इन्द्रियाणां विषयाणां तत्र उदाहरणम् उक्तं। तर्हि तस्मिन् पक्षे कश्चन पूर्वपक्षः, तस्मिन् विषये इदानीं तद् उक्तं विषयं स्वीकृत्य तत्र अग्रे चर्चा भवति। तत्र सर्वत्र समानस्वभावः नास्ति इति काचित् चर्चां तत्र उपस्थापयति आचार्यः। तत्र एवं तत्र तं विषयम् उपस्थाप्य तदनन्तरं तस्य खण्डनं करोति। तर्हि तत्र पूर्वपीठिकां वयं पश्यामः, इत्युक्ते अवतारिकां पश्यामः अग्रिम श्लोकस्य। तदनन्तरं श्लोकं पठामः। इन्द्रियाणि विषयग्राहकाणि तदुक्तम् इदानीं। यदा चक्षुरिन्द्रियं रूपविषयं गृह्णाति, तदनन्तरं घ्राणेन्द्रियः गन्धम् अनुभवति, स्वीकरोति, अवगच्छति, ग्राहयति। तत्र पश्यतु, इन्द्रियाणामपि विषयग्रहणे कश्चन भेदः अस्ति। कथं? घ्राणेन्द्रियः केवलं गन्ध एव गृह्णाति, श्रोत्रेन्द्रियः केवलं शब्दमेव गृह्णाति, रसनेन्द्रियः रसमेव गृह्णाति। परन्तु चक्षुरेन्द्रियस्य
स्वभावे कश्चन भेदः अस्ति। चक्षुरिन्द्रियः सजातीय प्रकाशम् अपि गृह्णाति, विजातीय पृथिवी इत्यादीनां रूपमपि गृह्णाति। तत्र द्वयोः अपि ग्रहणं भवति। चक्षुः सजातीयः नाम प्रकाशः अस्ति, विजातीयः नाम पृथिव्यादीनां रूपं, तद् विजातीयम् अस्ति। कारण प्रकाशस्य ग्रहणं भवति इति चक्षुः स्वभावः। तेन सह अन्येषां वस्तूनामपि दर्शनं तत्र भवति। एवमेव त्वगिन्द्रियस्य विषये अपि एवमेव अस्ति। त्वगिन्द्रियस्य विषये कथमस्ति? त्वगिन्द्रियः इन्द्रियं तु सजातीयं वायुं गृह्णाति। त्वगिन्द्रियेण किं भवति? वायुं गृह्णाति। त्वगिन्द्रियं वायोः स्पर्शः भवति, तत् सजातीयमस्ति, तस्य कृते निश्चितमस्ति तत्। परन्तु विजातीयानां पृथिव्यादीनां स्पर्शोऽपि भवति त्वगिन्द्रियेण, केवलं वायुस्पर्शः न। पृथिवी इति तत्र पृथिव्यादीनां स्पर्शोऽपि केन भवति? तत्तु विजातीयमस्ति, सजातीयं नास्ति। कारण पृथिव्यादीनाम् अवगमनम् इति त्वगिन्द्रियस्य कार्यं नास्ति। त्वगिन्द्रियस्य कार्यं वयं तत्र उक्तवन्तः, स्पर्शः वायु। तर्हि वायोः ग्रहणं यथा भवति तद्वत् पृथिव्यादीनामपि स्पर्शः भवति। तर्हि इदानीं वयम् इन्द्रियाणां कैटेगराइजेशन् कुर्मः, एकतालिकां कुर्मः। घ्राणेन्द्रियं तथा श्रोत्रेन्द्रियः, रसनेन्द्रियः, एते त्रयः किं भवति? सदृशग्राहकाः भवन्ति। त्वगिन्द्रियम् अनन्तरं चक्षुरिन्द्रियं च किं भवति? द्विसदृशग्राहकाः भवन्ति। द्विसदृशग्राहकाः भवन्ति, द्वयोः ग्रहणं भवति। तर्हि सदृशेन्द्रियग्राह्ये गन्धे तत्र अभिव्यञ्जकत्वं नास्ति। शब्दस्य विषये अपि अभिव्यञ्जकनियमः नास्ति इति तद् द्वारा ते वदन्ति। अतः सदृशेन्द्रियग्राह्ये गन्धे तत्र अभिव्यञ्जकः नास्ति, कारणं तत् सदृशमेव भवति। त्वगिन्द्रियं तदा चक्षुरिन्द्रियं विसदृशग्राहकाः भवन्ति। तर्हि तत्र समानता नास्ति। तर्हि समानता नास्ति चेत् कथं भवति तत्र? तर्हि घ्राण तथा श्रोत्रं तद् वस्तुतः किं भवति? सजातीय पृथ्वी तथा आकाश, तस्मिन् समवेत गन्ध तथा शब्दगुणयोः ग्राहकं भवति। तर्हि तत्र कुत्र अभिव्यञ्जकनियमः भवति? तत्र सदृशेन्द्रियग्राह्य गन्धे अभिव्यञ्जकनियमः नास्ति। एवं तेषाम् अभिप्राये किमस्ति? तत्रापि शब्दस्य तथा शब्दस्य तथा ध्वनेः मध्ये किमस्ति? कोऽपि अभिव्यञ्जकनियमः नास्ति इति पूर्वपक्षः। अनयोः मध्ये एवं यदा इन्द्रियाणां विषये उक्तं तत्र कश्चन अभिव्यञ्जकनियमः न दृश्यते, तत्र एतेन भिन्नमपि गृह्णाति। तर्हि एवं चेत् एतयोः द्वयोः मध्ये कथं ग्रहणग्राह्ययोः मध्ये यदा तत्र अभिव्यञ्जकनियमः नास्ति, ग्रहणनियमः नास्ति, तद्वत् ग्रहणग्राह्यनियमः नास्ति, तद्वत् एतयोः मध्ये अपि अभिव्यञ्जकनियमः नास्ति। जन्यजनकभावः एव भवति इति पुनरपि अत्र जन्यजनकभावम् आनयति। एतयोः द्वयोः मध्ये
अभिव्यक्तिनियमः अभिव्यञ्जकनियमः नास्ति, व्यङ्ग्यव्यञ्जकनियमः भवति। क्षम्यतां, जन्यजनकसम्बन्धः भवति इति तत्र पुनरपि एकवारं पूर्वोक्तकारिकायां यथा प्रतिपादितं शब्द ध्वनि एतयोः मध्ये अभिव्यञ्जकनियमः न जन्यजनकभावः भवति इति पुनरपि एक आक्षेपः, तम आक्षेपं मनसि निधाय आचार्यः 98तमकारिकाम् आरभते। कारिकां पठामि, तदनन्तरं तस्य विवरणं कुर्मः। इदानीं तस्य अवतारिकाम् अहं प्रतिपादितवान्। सदृशग्रहणानां च गन्धादीनां प्रकाशकम् निमित्तं नियतं लोके प्रतिद्रव्यमवस्थितम्। पुनरेकवारं सदृशग्रहणानां च गन्धादीनां प्रकाशकम् निमित्तं नियतं लोके प्रतिद्रव्यमवस्थितम्। सदृशग्रहणानां च गन्धादीनां प्रकाशकं निमित्तं नियतं लोके प्रतिद्रव्यम् अवस्थितम् इति पदच्छेदः। सदृशग्रहणानां च गन्धादीनां प्रकाशकं निमित्तं नियतं लोके प्रतिद्रव्यम् अवस्थितम् इति पदच्छेदः। सदृशग्रहणानां गन्धादीनां प्रकाशकम् इति रीत्या योग्यता। सदृशग्रहणानां सजातीयानां द्रव्याणां गुणग्रहणम्। यदा सदृशग्रहणानां गन्धादीनाम् इत्युक्ते यदा एवमस्ति, गन्धः, रसः, शब्दः, एते सर्वदा स्वयं प्रकाशकाः भवेयुः इति नास्ति। अर्थात् सजातीयानां द्रव्याणां गुणमेव गृह्णाति। तत्र सदृशग्रहणानां गन्धादीनां, सदृशं नाम स्व आश्रय सदृशम् इन्द्रियं, ग्रहणं ग्राहकं येषां तेषां सदृशग्रहणानाम् इति। स्व आश्रय सदृशम् इन्द्रियं ग्रहणम् अथवा ग्राहकं येषां तेषां सदृशग्रहणानां गन्धादीनां प्रकाशकम् अभिव्यञ्जकं। तत्र कथं भवति अहं किञ्चित् उदाहरणेन प्रतिपादयामि, तदनन्तरं वयं कारिकां प्रति आगच्छामः। भवन्तः जानन्ति कुङ्कुमम् इति अस्ति, कश्मीरदेशे भवति। कुङ्कुमम् इति प्रसिद्धमस्ति। तस्य गन्धः अस्ति, कुङ्कुमस्य गन्धः भवति। परन्तु कुङ्कुमस्य गन्धः स्वयं न भवति। कुङ्कुमस्य गन्धः कदा भवति? कुङ्कुमस्य गन्धः गोघृते यदि तद् योजयति, यदा कुङ्कुमे किञ्चित् गोघृतं स्थापयित्वा तत्र तद् योजयति चेत् तस्य गन्धः स्पष्टः भवति, कुङ्कुमस्य गन्धः स्पष्टः भवति। अन्यथा कुङ्कुमस्य गन्धः स्पष्टः न भवति। तर्हि कुङ्कुमस्य गन्धस्य अवगमनाय अभिव्यक्तिनिमित्तं
तत्र किम् आवश्यकम्? कुङ्कुमस्य अभिव्यञ्जकं किमस्ति? अत्र कुङ्कुमस्य अभिव्यञ्जकम् इति घृतमस्ति। कुङ्कुमस्य अभिव्यञ्जकं सद्य घृतमस्ति। कारण कुङ्कुमस्य गन्धस्य अवगमनाय अभिव्यक्ति निमित्तं गोघृतस्य योजनं करणीयं भवति। तर्हि तत्र सदृशेन्द्रियग्राह्य गन्धे अभिव्यञ्जक नियमः अस्ति। तत्र कश्चन अभिव्यञ्जक नियमः अस्ति। सदृशेन्द्रियग्राह्यम् अस्ति तत्। तत्र किमस्ति? तत्र एतद्द्वयं तत्र कुङ्कुमे घृतयोजनेन तत्र कुङ्कुमस्य अवगमनं भवति, गन्धस्य अवगमनं भवति। एवमेव तत्र शब्दस्यापि तत्र अभिव्यञ्जक नियमः भवति। यदा कुङ्कुमस्य गन्धः पूर्वमस्ति परन्तु तद् अभिव्यक्तं न भवति, तत्र किं योजयति? गोघृतयोजनेन तत्र किं भवति? सः अभिव्यक्तः भवति। एवमेवं शब्दः अपि पूर्वमस्ति, तत्र ध्वनिसंयोगेन ध्वनिना तस्य किं भवति? अभिव्यक्तिः भवति इति आशयः। अभिव्यक्तिः भवति। तदेव वक्तुम् तदेव कारिकायाः सारांशः। तदेव सदृशग्रहणानां गन्धादीनां सजातीयानां द्रव्याणां गुणमेव गृह्णाति। यदा गन्धरसादीनां प्रकाशकम् इति रीत्या योग्यता, अर्थात् अभिव्यञ्जकम् इति सामर्थ्यम्। अभिव्यञ्जकं गन्धरसादीनामपि तत्र किं पश्यति? अभिव्यञ्जकम् इति तत्र नियमः। यदा उदाहरणं गोघृतं कुङ्कुमस्य अभिव्यञ्जकं भवति, तर्हि सः योग्यता इति योग्यता, प्रकाशकम् इति योग्यता, अभिव्यञ्जकम् इति योग्यता नियतं वर्तते। तद् निश्चितमस्ति, तद् नियतं वर्तते, तद् निश्चितमस्ति। यदा एकस्य तत्र वस्तुनः तत्र पूर्वमस्ति परन्तु सः अभिव्यक्तः न भवति, तस्य अभिव्यक्तिनिमित्तम् अन्ययोजनेन तत्र तस्य अभिव्यक्तिः भवति इति नियमः तु लोके अस्ति। उदाहरणेन तत् स्पष्टं जातम्। उदाहरणेन अहं स्पष्टीकृतवान्। एवं तर्हि तावत्पर्यन्तम् एकपङ्क्ति। सदृशग्रहणानां गन्धादीनां प्रकाशकम् इति रीत्या योग्यता, अभिव्यञ्जकम् इति रीत्या योग्यता नियतं वर्तते, निश्चितं वर्तते। लोके प्रतिद्रव्यं, लोके प्रतिद्रव्यं प्रत्येकं द्रव्यस्य अवस्थितम् इति अस्ति। अवस्थितम् अवस्थितम् इति दृश्यते। तर्हि तत्र प्रतिद्रव्यम् इयं योग्यता अवस्थितं वर्तते। प्रकाशकं तत्र एवं पुनरपि पश्यामः। तत्र सदृशग्रहणानां गन्धादीनां प्रकाशकम् इति रीत्या योग्यता नियतं वर्तते। लोके प्रतिद्रव्यम् इयं योग्यता अवस्थितं भवति, अवस्थितं भवति, अवस्थितं दृश्यते, अवस्थितं दृश्यते इति तथा वर्तते इति दृश्यते। सदृशग्रहणानां गन्धादीनां प्रकाशकं निमित्तं तदपि तत्र योजनीयं भवति। तदेव एकः शब्दः तत्र युक्तः योजितः नास्ति। प्रकाशकं निमित्तं, प्रकाशकं निमित्तं नियतं, लोके नियतं
अवस्थितम् अस्ति इति अर्थः। प्रतिद्रव्यम् अन्वयं किञ्चित् परिवर्तनं कुर्मः वयं। सदृशग्रहणानां गन्धादीनां प्रकाशकम् अभिव्यञ्जकं निमित्तम् अभिव्यञ्जकं निमित्तम् तत्र अभिव्यञ्जकं निमित्तमस्ति। तत्र पश्यतु गोघृतमिति अभिव्यञ्जकं निमित्तमस्ति। कस्य? कुङ्कुमस्य। कुङ्कुमस्य प्रकाशनाय अभिव्यञ्जनाय निमित्तमस्ति गोघृतं। तत् प्रतिद्रव्यं लोके नियतम् अवस्थितम् अस्ति। तत्र पश्यतु कुङ्कुमगन्धाभिव्यञ्जकं गोघृतं नियतं वर्तते। एवं च सदृशेन्द्रियग्राह्ये गन्धे अभिव्यञ्जकनियम इव तादृशे शब्दे अभिव्यञ्जकनियमः आस्ताम् न च एतावता गन्ध इव अभिव्यङ्ग्यत्व हानिः इत्यर्थः। अर्थात् तत्र अभिव्यङ्ग्यत्व हानिः न भवति। शब्दस्यापि अभिव्यञ्जकनियमः अस्ति। शब्दस्यापि यदा इतः पूर्वम् अभिव्यञ्जकनियमम् अस्माभिः उक्तं लोके तथा दृश्यते, नियतमस्ति, तादृशं निमित्तं प्रतिद्रव्यं लोके नियतं स्थितमस्ति, अवस्थितमस्ति। तद्वत् किमस्ति? तद्वत् शब्दस्य ध्वनिना अभिव्यक्तिः भवति इति अभिव्यञ्जकनियमः अपि तत्रापि अवस्थितः अस्ति इत्याशयः। पूर्वमेव निश्चितमस्ति इत्यर्थः। यदा लोकेऽपि प्रकाशकम् अभिव्यञ्जकं निमित्तं प्रतिद्रव्यं लोके नियतम् अवस्थितं वर्तते। तद्वत् अत्रापि एवं निश्चितमस्ति इति आचार्यः तस्य पुनरपि एकवारं तत्र अभिजन्यजनकभावः अस्ति, तत्र किं नास्ति इति तत्रापि व्यङ्ग्यव्यञ्जकभावः नास्ति इति पक्षस्य खण्डनं कर्तुम् आचार्यः पुनरपि एकवारं प्रयत्नं कृतवान्। तत्र व्यङ्ग्यव्यञ्जकभावः अस्ति, अभिव्यक्तिनियमः तत्र अस्ति इत्येव आचार्यः तत्र उपस्थापितवान्। तावदेव एतस्य कारिकायाः विषये वक्तव्यमस्ति। एकवारं पठित्वा वयम् अग्रे गच्छामः। सदृशग्रहणानां च गन्धादीनां प्रकाशकम् निमित्तं नियतं लोके प्रतिद्रव्यमवस्थितम् इति 98तमा कारिका अत्र इदानीं समाप्ता। अग्रे तत्र अग्रिमः विषयः नाम समानः विषयः अग्रे सरति। अवतारिकां कथयामि। विषयः स एव, स्फोटस्य अभिव्यञ्जकस्वभावः नास्ति इति पक्षः। तत्र भिन्नभिन्न उदाहरणानि अथवा भिन्नभिन्न दृष्टान्तं स्थापयित्वा तस्य खण्डनं कर्तुं प्रयत्नः स्फोटस्य अभिव्यञ्जकस्वभावस्य। इदानीं कश्चन दोषः अत्र दर्शयति। प्रकाशः अभिव्यञ्जकः भवति रूपस्य इति उक्तं भवति। तर्हि तं स्वीकृत्य इदानीं वदति अभिव्यञ्जकस्य प्रकाशस्य किं वदामः? तस्य वृद्धिः वा ह्रासः? प्रकाशः बहु उत्तमः अथवा अल्पः, तदेव वृद्धिः ह्रासः च। तेन किं भवति?
प्रकाशे वृद्धिः भवति, ह्रासः भवति। प्रकाशः किमस्ति? प्रकाशकः व्यञ्जकः। तर्हि व्यञ्जके यः वृद्धिः भवति, यः ह्रासः भवति, तत्तु घटे नास्ति। तत्तु घटे नास्ति। यदा प्रकाशः वृद्धः अस्ति, बहुवृद्धिः अभवत्, घटस्य वृद्धिः न भवति। प्रकाशस्य ह्रासः जातः इति कृत्वा घटस्य ह्रासः अपि न जायते। तर्हि अत्र तु तथा नास्ति। अत्र तु स्फोटस्य अभिव्यञ्जकः कः? स्फोटस्य अभिव्यञ्जकः अस्ति प्राकृतध्वनिः। स्फोटस्य अभिव्यञ्जकः प्राकृतध्वनिः अस्ति। तर्हि प्राकृतध्वनौ तत्र यः भेदः भवति, तत्र उच्चारणे भेदः भवति चेत् तत्र घटस्फोटः, पटस्फोटः इत्यादि भेदः भवति। कारण ध्वनौ यदि इतस्ततः भवति, गकारस्य स्थाने पकारः भवति, पकारस्य स्थाने खकारः भवति इति किञ्चित् भेदः ईषदिव भवति, तर्हि तत्र भेदः वर्तते। तत्र व्यञ्जकभेदः व्यङ्ग्यभेदः भवति। अत्र घट प्रकाशयोर्मध्ये तत्र किं नास्ति? व्यङ्ग्यस्य व्यञ्जकस्य भेदः व्यङ्ग्येन दृश्यते। यदा प्रकाशे यः भेदः भवति, सः भेदः घटे नास्ति। परन्तु ध्वनौ यः भेदः भवति, सः तु शब्दे भवति। तर्हि भवन्तः कथं व्यङ्ग्यव्यञ्जकत्वं कथयितुं शक्यते इति प्रश्नः। प्रकाशे वृद्धिः ह्रासः, व्यञ्जके प्रकाशे वृद्धिः ह्रासः, व्यङ्ग्ये घटे न भवति। परन्तु व्यञ्जके ध्वनौ यः भेदः भवति, सः भेदः व्यङ्ग्ये शब्दे दृश्यते। तर्हि तत् कथं व्यङ्ग्यव्यञ्जकयोः युक्तं भवति? तस्मात् शब्दविषये व्यङ्ग्यव्यञ्जकभावं त्यक्त्वा जन्यजनकभावमेव स्वीकर्तव्यम् इति पूर्वपक्षः। इति कश्चन पुनः पक्षः। तस्मात् ध्वनि शब्दविषये व्यङ्ग्यव्यञ्जकभावः मा भवतु, तत्र जन्यजनकभावः भवतु इति तत्र एवमस्ति। तथा पक्षः तस्य पक्षस्य खण्डनं कर्तुम् अग्रिमा कारिकां पठामः। प्रकाशकानां भेदाश्च प्रकाश्योऽर्थोऽनुवर्तते। तैलोतकादिभेदे तत् प्रत्यक्षं प्रतिबिम्बके। पुनरप्येकवारं। प्रकाशकानां भेदाश्च प्रकाश्योऽर्थोऽनुवर्तते। तैलोतकादिभेदे तत् प्रत्यक्षं प्रतिबिम्बके। प्रकाशकानां भेदान् च प्रकाश्यः अर्थः अनुवर्तते। तैलोतकादि भेदे तत् प्रत्यक्षं प्रतिबिम्बके इति पदच्छेदः। प्रकाशकानां
भेदान् च प्रकाश्यः अर्थः अनुवर्तते। तैलोदकादिभेदे तत् प्रत्यक्षं प्रतिबिम्बगे इति अस्ति पदच्छेदः। प्रकाशः अर्थः अर्थात प्रकाशस्य विषयीभूतः पदार्थः। प्रकाशः अर्थः इत्युक्ते प्रकाशस्य विषयीभूतः पदार्थः। प्रकाशकानां भेदान्, प्रकाशकानाम् इत्युक्ते अभिव्यञ्जकानाम्, अभिव्यञ्जकानां भेदान्, भेदान् इत्युक्ते तस्य भिन्न भिन्न वर्णाः इति वयं पश्यामः। अनुवर्तते, तदनुवर्तते इति अस्ति। प्रकाशकानां भेदान् प्रकाश्यः अर्थः अनुवर्तते, तद् तत्र प्रतिबिम्बति लोके। भवान् एकम् उदाहरणम् उक्तवान्, यदा प्रकाशः भवति घटे परिवर्तनं भवति इति। तथा सर्वदा नास्ति। लोकेऽपि किमस्ति? प्रकाशकानां भेदान् प्रकाशः अर्थः अनुवर्तते। यदा उदाहरणाय तैलोदकादिभेदे प्रतिबिम्बके प्रत्यक्षं भासते, तत्र एवमस्ति। अभिव्यञ्जकानां स्वभावविशेषः अभिव्यङ्ग्येऽपि दृश्यते। व्यञ्जकानां भेदानुसारं व्यङ्ग्येऽपि भेदः भवति। उदाहरणाय तैलं, जलं, दर्पणम् इति त्रितयं स्वीकुर्मः। एकः सूर्यः, तस्य प्रतिबिम्बं त्रिषु स्थानेषु दृश्यते। कुत्र कुत्र? जले, तैले, दर्पणे च। तत्र यदि तैले वयं प्रतिबिम्बं पश्यामः, तत्र प्रकाशकमस्ति तैलं, प्रकाशः अर्थः अस्ति सूर्यः। परन्तु सूर्यस्य प्रतिबिम्बः तैले भवति चेत् तस्य सूर्यस्य अरुणवर्णः न भवति, तैलस्य श्यामवर्णः भवति। अरुणवर्णः तत्र न भवति। तत्र तैलस्य वर्णः यः भवति भेदः, सः अभिव्यङ्ग्ये सूर्ये दृश्यते तत्र। तदेव पुनः जले प्रतिबिम्बते, तत्र भिन्नः वर्णः भवति। आकारेऽपि परिवर्तनं भवति। यदा दर्पणमपि भिन्न भिन्न प्रकाराणि दर्पणानि भवन्ति। अवनतदर्पणमपि अस्ति, उन्नतदर्पणमपि अस्ति। यदा भवतां वाहनेषु यत् दर्पणं भवति तद् उन्नतं दर्पणं भवति। तद् दूरतः यदा आगच्छति तत् समीपमिव दर्शयति। आकारेऽपि भेदः भवति। तत्र भवन्तः मुखं पश्यति चेत् भिन्न आकारेण दृश्यते। तर्हि तत्र प्रकाशकमस्ति दर्पणं, प्रकाश्यः अर्थः, परन्तु तत्र दृश्यते न भेदः। तत्र सूर्यस्य प्रतिबिम्बः भवति, भिन्न आकारेण भवति। तर्हि तैले वा भवतु, जले वा भवतु, दर्पणे वा भवतु, एकस्यैव सूर्यस्य पदार्थस्य प्रकाश्यस्य पदार्थस्य प्रकाश्यः पदार्थः प्रकाशकानां भेदान् अनुवर्तते। तथा कथं वक्तुं न शक्यते प्रकाशकस्य भेदः प्रकाशे नास्ति इति। तद्वत् व्यञ्जकस्य ध्वनेः भेदः व्यङ्ग्ये भवति इति कथनस्य आशयः। व्यङ्ग्ये शब्दे भवति इति व्यञ्जकस्य ध्वनेः भेदः, कारण सः प्रकाशकमस्ति। प्रकाश्यं किमस्ति? शब्दः अस्ति। तर्हि प्रकाश्यस्य शब्दस्य अथवा प्रकाशः शब्दः प्रकाशकानां ध्वनीनां भेदान् अनुवर्तते। तल्लोके दृश्यते। दृष्टान्तेन आचार्यः प्रतिपादितवान्। तैलोदकादिभेदे प्रतिबिम्बके, तैलम्, उदकं, दर्पणम् इत्यादि नाना प्रतिबिम्बेषु तत्प्रत्यक्षं भासते, तत्प्रत्यक्षं दृश्यते। तत्र किमपि
एवं नास्ति। सर्वं दृश्यते एव, लोके दृश्यते इत्युक्ते तत्र प्रकाशः अर्थः प्रकाशकानां गुणान् अनुसरति इति दृश्यते। प्रकाश्यः अर्थः कस्य गुणमनुसरति? प्रकाशकानां गुणम् अनुसरति इति दृश्यते लोके। एवमेव प्रकाश्यः स्फोटः प्रकाशकानां प्राकृतध्वनीनां स्वभावभेदान् अनुसरति कदाचित्। इत्युक्ते पुनरपि एकवारं प्रकाश्यः स्फोटः प्रकाशकानां प्राकृतध्वनीनां स्वभावभेदं स्वीकरोति। तेन कारणेन ध्वनिस्फोटयोः मध्ये यः व्यङ्ग्यव्यञ्जकभावः भवति सः न हन्यते, तस्य कापि बाधा नास्ति। तयोर्मध्ये ध्वनिस्फोटयोः मध्ये यः व्यङ्ग्यव्यञ्जकभावः भवति सः भावः न हन्यते, तस्य कापि बाधा नास्ति इति आचार्यः तत्र एतेन श्लोकेन प्रतिपादयितुम् इच्छति। विषयः स्पष्टः जातः। अन्वयं पश्यामः। प्रकाशकानां भेदान् प्रकाश्यः अर्थः अनुवर्तते। तत् तैलोदकादिभेदे प्रतिबिम्बके प्रत्यक्षं भासते। तैलोदकादिभेदे प्रतिबिम्बके प्रत्यक्षं भासते इति श्लोकस्य अन्वयः। अर्थः स्पष्टः जातः इति मन्ये। तत्र विवरणं पर्याप्तम् अस्ति इति मन्ये। तर्हि वयम् एकवारं पठामः, श्लोकं पठामः। प्रकाशकानां भेदांश्च प्रकाशोऽर्थोऽनुवर्तते। तैलोदकादिभेदे तत् प्रत्यक्षं प्रतिबिम्बके। अस्तु, तर्हि वयम् अद्य अत्र समापयामः।